अथ 12 सर्गः। सप्रविश्याश्रमपदम् लक्ष्मणो राघवानुजः अगस्त्यशिष्यमासाद्य वाक्यमेतदुवाचः। राजा दशरथो नाम ज्येष्ठस्तस्य सुतो बली। रामः प्राप्तो मुनिम् द्रष्टुम् भार्यया सह सीतया। लक्ष्मणो नाम तस्याहम् भ्राता त्ववरजोहितः। अनुकूलश्च भक्तश्च यदि ते श्रोत्रमागतः। ते वयम् वनमत्युग्रम् प्रविष्टाः पितृशासनात्। द्रष्टुमिच्छामहे सर्वे भगवन्तम् निवेद्यताम्। तस्य तद्वचनम् श्रुत्वा लक्ष्मणस्य तपोधनः तथेत्युक्त्वाग्निशरणम् प्रविवेश निवेदितुम्। स प्रविश्य मुनिश्रेष्ठम् तपसा दुष्प्रदर्शनम्। कृताञ्जलिरुवाचेदम् रामागमनमञ्जसा। यथोक्तम् लक्ष्मणेनैव शिष्योऽगस्त्यस्य सम्मतः। पुत्रौ दशरथस्येमौ रामो लक्ष्मण एव च। प्रविष्टावाश्रमपदम् सीतया सह भार्यया। द्रष्टुम् भवन्तमायातौ शुश्रूषार्थमरिन्दमौ। यदत्रानन्तरम् तत्त्वमाज्ञापयितुमर्हसि। ततः शिष्यादुपश्रुत्य प्राप्तम् रामम् स लक्ष्मणम्। वैदेहीम् च महाभागामिदम् वचनमब्रवीत्। दिष्ट्या रामश्चिरस्याद्यद्द्रष्टुम् माम् समुपागतः। मनसा काङ्क्षितम् ह्यस्य मयाप्यागमनम् प्रति। गम्यताम् सत्कृतो रामः स भार्यः सह लक्ष्मणः। प्रवेश्यताम् समीपम् मे किमसौ न प्रवेशितः। एवमुक्तस्तु मुनिना धर्मज्ञेन महात्मना। अभिवाद्याब्रवीच्छिष्यस्तथेति नियताञ्जलिः। तदा निष्क्रम्य सम्भ्रान्तः शिष्यो लक्ष्मणमब्रवीत्। कोऽसौ रामो मुनिम् द्रष्टुमेतु प्रविशतु स्वयम्। ततो गत्वाश्रमपदम् शिष्येण सह लक्ष्मणः। दर्शयामास काकुत्स्थम् सीताम् च जनकात्मजाम्। तम् शिष्यः प्रश्रितम् वाक्यमगस्त्यवचनम् ब्रुवन्। प्रावेशयद्यथा न्यायम् सत्कारार्हम् सुसत्कृतम्। प्रविवेश ततो रामः सीतया सह लक्ष्मणः। प्रशान्तहरिणाकीर्णमाश्रमम् ह्यवलोकयन्। स तत्र ब्रह्मणस्थानमग्नेः स्थानम् तथैव च। विष्णोस्थानम् महेन्द्रस्य स्थानम् चैव विवस्वतः। सोमस्थानम् भगस्थानम् स्थानम् कौबेरमेव च। धातुर्विधातुस्थानम् च वायोस्थानम् तथैव च। स्थानम् च पाशहस्तस्य वरुणस्य महात्मनः। स्थानम् तथैव गायत्र्या वसूनाम् स्थानमेव च। स्थानम् च नागराजस्य गरुडस्थानमेव च। कार्तिकेयस्य च स्थानम् धर्मस्थानम् च पश्यति। ततः शिष्यैः परिवृतो मुनिरप्यभिनिष्पतत्। तम् ददर्शाग्रतो रामो मुनीनाम् दीप्ततेजसा। अब्रवीद्वचनम् वीरो लक्ष्मणम् लक्ष्मिवर्धनम्। बहिर्लक्ष्मणनिष्क्रामत्यगस्त्यो भगवान् ऋषिः। औदार्येणावगच्छामि निधानम् तपसामिमम्। एवमुक्त्वा महाबाहुरगस्त्यम् सूर्यवर्चसम्। जग्राहापततस्तस्य पादौ च रघुनन्दनः। अभिवाद्य तु धर्मात्मा तस्थौ रामः कृताञ्जलिः। सीतया सह वैदेह्या तदा रामः स लक्ष्मणः। प्रतिगृह्य च काकुत्स्थमर्चयित्वा सनोदकैः। कुशलप्रश्नमुक्त्वा च आस्यतामिति सोऽब्रवीत्। अग्निम् हुत्वा प्रदायार्घ्यमतिथीन् प्रतिपूज्य च। वानप्रस्थेन धर्मेण स तेषाम् भोजनम् ददौ। प्रथमम् चोपविश्याथ धर्मज्ञो मुनिपुङ्गवः। उवाच राममासीनम् प्राञ्जलिम् धर्मकोविदम्। अग्निम् हुत्वा प्रदायार्घ्यमतिथिम् प्रतिपूजयेत्। अन्यथा खलु काकुत्स्थतपस्वी समुदाचरन्।
दुःसाक्षीव परे लोके स्वानि मांसानि भक्षयेत् राजा सर्वस्य लोकस्य धर्मचारी महारथः पूजनीयश्च मान्यश्च भवान् प्राप्तः प्रियातिथिः एवमुक्त्वा फलैर्मूलैः पैश्चान्यैश्च राघवम् पूजयित्वा यथा कामम् ततोऽगस्त्यस्तमब्रवीत् इदम् दिव्यम् महच्चापम् हेम वज्रविभूषितम् वैष्णवम् पुरुषव्याघ्रनिर्मितम् विश्वकर्मणा अमोघः सूर्यसङ्काशो ब्रह्मदत्तः शरोत्तमः दत्तौ मम महेन्द्रेण तूणीचाक्षय्यसायकौ सम्पूर्णौ निशितैर्बाणैर्ज्वलद्भिरिव पावकैः महाराजतकोशोऽयमसिर्हेम विभूषितः अनेन धनुषा राम हत्वा सङ्ख्ये महासुरान् आजहार श्रियम् दीप्ताम् पुरा विष्णुर्दिवौकसाम् तद्धनुस्तौ च तूणी च शरम् खड्गम् च मानदा जयाय प्रतिगृह्णीष्व वज्रम् वज्रधरो यथा एवमुक्त्वा महातेजाः समस्तम् तद्वरायुधम् दत्त्वा रामाय भगवानगस्त्यः पुनरब्रवीत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 12 सर्गः।